गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. ओम ओम नारायण. ಇಲ್ಲಿ अत्र व्यावहारिकदृष्ट्या लोकाः अपेक्षिताः. व्यावहारिकदृष्ट्या लोकाः जीवानां कर्माचरणं दट् कर्मणः फलप्राप्तिः लोकरूपेण इति व्यावहारिकदृष्ट्या. व्यावहारिकदृष्ट्या इत्युक्ते आत्मानं कर्तृभोक्तृं मत्वा आत्मानं जीवं मत्वा व्यवहरति. जीवस्य करणानि सन्ति, देहेन्द्रियादीनि सन्ति. तेन सः कर्म कर्तुमिच्छति, कर्मणां फलं च अनुभवितुमिच्छति. कर्मकरणाय प्रपञ्चः अपेक्षितः लोकः, कर्मकरणाय मनुष्यलोकः अपेक्षितः. तस्य तेषां कर्मणां फलानुभवाय भोगानुभवाय मनुष्यलोकेपि कश्चन भोगो अस्ति. उपरितनलोकाः स्वर्गादयो लोकाः तत्फलभूताः सन्ति. पुण्यफलं चेत् स्वर्गं, पापफलं चेत् नरकम् इति. एवं अथवा नरकं वा अथवा पशुत्वप्राप्तिर्वा. एवं लोकः अपेक्षितः. अतएव मीमांसकाः व्यावहारिकदृष्ट्यैव पश्यन्ति. मीमांसकाः व्यावहारिकदृष्ट्यैव पश्यन्ति. बौद्धाः केवलं पारमार्थिकमेव पश्यन्ति, निर्वाणमात्रं. तेषाम् एक एव पुरुषार्थः निर्वाणं. निर्वाणम् एक एव पुरुषार्थश्चेत् तेन व्यवहारे कर्म आचरणं तस्य फलरूपेण फलानुभवः इहलोके सुखानुभवो वा अथवा परलोके स्वर्गादिलोकेषु वा अनुभवो वा न तेषां, यद्यपि ते न निराकुर्वन्ति, अङ्गीकुर्वन्ति, किन्तु तस्य प्राधान्यं नास्ति. अत्र पश्य, यद्यपि अस्ति किन्तु अस्मत् सिद्धान्ते व्यवहारमुपेक्ष केवल पारमार्थिकसत्तैव उच्यते. पारमार्थिकमित्युक्ते मोक्षमात्रम् उच्यते. मोक्षः मोक्षसाधनम्. अत्र बौद्धमते मोक्षः मोक्षसाधनम् एतदेव पुनः पुनः विचार्यते. तस्यैव साधनानि. सर्वेपि सन्यासिनो भवन्ति, भिक्षवः बौद्धभिक्षवो भवितुमिच्छन्ति. तत्र किं तत् अष्टाङ्गयोगमार्गम् अनुष्ठातुमिच्छन्ति, देन् निर्वाणं प्राप्तुमिच्छन्ति, तावदेव. किन्तु अत्र सर्वेपि अन्योपि अस्ति. सर्वेपि निर्वाणाय अधिकारिणो न भवन्ति. कुतः? सर्वेषां वैराग्यं नास्ति. ते इहलोकपरलोकसुखादिकम् इच्छन्ति. एकं. यदि इहलोकपरलोकसुखं नेच्छन्ति चेदपि अन्तःकरणशुद्धिरपेक्षिता. तदर्थं कर्माणि आचरितव्यानि. कर्मयोगं विना केवलसन्यासेन स्थातुं न शक्यते. अतएव वैदिकधर्मे कर्म उभयार्थं कर्मोक्तं. सकामकर्माणि आचर्य अनुष्ठाय तस्य फलमनुभवितुम् अवकाशो अस्ति, इहलोको वा परलोको वा. द्वितीयञ्च अन्तःकरणशुद्ध्यर्थं कर्मयोगे रूपेण तान्येव कर्माणि आचरन्ति. अत्र व्यवहारार्थम् एतदुभयमपि अपेक्षितं. व्यवहार इत्युक्ते प्रपञ्चस्य अवस्थानाय. प्रपञ्चः कथं तिष्ठति? प्रपञ्चे त्रिविधाः भवन्ति. सकामिनो भवन्ति, निष्कामिनः कर्मयोगिनो भवन्ति, केवलमुमुक्षवः सन्यासिनोपि भवन्ति. एतेषां त्रिविधजनानाम् आश्रयः प्रपञ्चः. त्रिविधजनानाम् आश्रयः प्रपञ्चः व्यवहारे सामाजिकव्यवस्था भवेत्.
सामाजिकव्यवस्थायाम् एतादृशत्रिविधाः अपि जनाः सन्ति। यदि केवलं निर्वाणम् एव एकमेव मनसि कृत्वा व्यवहारः निर्मातुं शक्यते किम्? व्यवहार इत्युक्ते सामाजिकव्यवस्था। केवलं मोक्षार्थमेव सामाजिकव्यवस्था कर्तुं शक्यते? अत एव वैदिकधर्मे एतत्त्रयमस्ति, त्रयाणां व्यवस्था अस्ति। तेषां सकामिनां नास्ति व्यवस्था, निष्कामिनामपि नास्ति, केवलं निर्वाणं। केवलं निर्वाणम् इत्युक्ते समाजः कथं चलति? सङ्घजीवनं कथं चलति? अत्र महान् दोषः उत्पन्नः। मीमांसकाः केवलं कर्मणः फलं परलोकं स्वर्गमेव इच्छन्ति। ते स्वर्गमेव पुरुषार्थं मन्यन्ते। स्वर्गसुखमेव परमपुरुषार्थः मीमांसकानां पक्षे। कर्मणः प्राधान्यं, तर्हि स्वर्गप्राप्त्यर्थं कर्म। क्वचित् मीमांसकेषु मोक्षवादिनोपि सन्ति, किन्तु तत्रापि कर्मणैव मोक्षम् इच्छन्ति। कथं तत् संक्षेपेण, अतिसंक्षेपेण वदामि। कर्म त्रिविधं: प्रारब्धं, सञ्चितम् अथवा सञ्चितं, प्रारब्धम्, आगामि च। सो वदति, सञ्चितकर्माणि नूतनपुण्यकर्माणि नाचरति चेत्, नूतनपुण्यकर्माणि पापकर्माणि नाचरति चेत् सञ्चितकर्माणि नोत्पद्यन्ते। प्रारब्धम् अनुभवेनैव क्षयो भवति। प्रारब्धं कर्म अनुभवेनैव क्षीणं भवति। नूतनकर्माणि नाचरिष्ये, किन्तु विद्यमानकर्माणि कथं क्षयं प्राप्नुवन्ति? सञ्चितकर्माणि। सो मन्यते नित्यकर्मणाम् आचरणेन सञ्चितकर्म क्षीणं भवति। नित्यकर्मणाम् आचरणेन सञ्चितकर्म क्षीणं भवति। नित्यकर्मणां फलं केवलं पापनाशः, सञ्चितकर्मनाशः, केवलं सञ्चितकर्मनाशः। काम्यकर्माणि नाचरामि। काम्यकर्मणि आचरिते सति आगामिकर्म भवति, सञ्चितकर्म नूतनं जायते। काम्यकर्माणि त्यजामि। अत एव तेषां पक्षे सन्यास इत्युक्ते काम्यकर्मणां त्यागः, तावदेव। काम्यकर्मणां त्यागः। नित्यकर्म किमर्थं? नित्यकर्म तु सञ्चितकर्मणां क्षयाय। प्रारब्धकर्म तु अनुभवेनैव नश्यति। एवम् एकस्मिन् जन्मनि वा अथवा द्वित्रा जन्मसु वा सर्वाणि कर्माणि नश्यन्ति। यदा सर्वाणि कर्माणि नश्यन्ति पुनर्जन्म न भवत्येव। तदा शरीराभावे, जन्माभावे आत्मस्वरूपे अवस्थानं मोक्षः सिद्ध्यति। पुनर्जन्मरहितः मोक्ष आत्मस्वरूप मोक्षः सिद्ध्यति इति। यद्यपि श्रवणाय अयं साधनक्रमः आकर्षणीयः भाति, किन्तु तत्र किञ्चित् सूक्ष्मतया विचारिते सति अयं तु भ्रान्तिरूपः एव तत्र नास्ति। सो मीमांसके उभयपक्षमस्ति, मोक्षपक्षः, स्वर्गपक्षः। प्राधान्येन ते स्वर्गपक्षमेव आश्रित्य तेषां सिद्धान्तः प्रवर्तते। अनन्तरकालीनमीमांसकाः एतत् कर्मणां मोक्षः, मोक्षमपि पुरुषार्थम् अङ्गीकृत्य कर्मणां मोक्षं वदन्ति। अत्र संक्षेपेण तेषां पक्षं निरस्यामि। अत्र प्रारब्धम् अनुभवेन नश्यति, तदस्तु नाम। किन्तु सञ्चितं कथं नश्यति? सञ्चितं नित्यकर्मणाम् अनुष्ठानेन सञ्चितं नश्यति इति। अत्र महान् दोषः अस्ति। सञ्चितकर्म अनादि अस्ति, अनन्तमस्ति। सञ्चितकर्माणि द्वित्राणि न सन्ति।
अतीत बहुजन्मसु आचरितकर्मणां फलं सञ्चितम् असङ्ख्याकमस्ति। सञ्चितकर्माणि बहूनि सन्ति, असङ्ख्याकानि सन्ति। अत एव तानि तत्रापि असङ्ख्याकानि सन्ति। केवलं नित्यकर्मणि एकस्मिन् जन्मनि नित्यकर्मणाम् अनुष्ठानेन तानि सर्वाण्यपि न नश्यन्ति। अयं दोषः, महान् दोषः। द्वितीयदोषः, सञ्चितकर्मसु पुण्यकर्माणि सन्ति, पापकर्माणि सन्ति। नित्यकर्मणाम् अनुष्ठानेन पापकर्माणि नश्यन्ति, न तु पुण्यकर्माणि। पुण्यकर्मणां फलं तु अनुभवेनैव नश्यति। अत एव सञ्चितकर्मणां नाशो न भवति, पुनर्जन्म आयात्येव। तृतीयं कारणम्, अहं काम्यकर्माणि नानुतिष्ठामि, केवलं नित्यकर्माणि, क्वचित् प्रायश्चित्तकर्माणि एतदेव करोमि इत्युक्ते एतदपि अनुष्ठातुं न शक्यते। केवलं नित्यकर्माणि आचरामि, केवलं नित्यकर्माणि आचरिष्ये, काम्यकर्माणि नाचरिष्ये इत्युक्ते तत्र कामनारहितः कथं स्थातुं शक्नोति? यावन् मोक्षप्राप्तिः तावत् कामनारहितः, यावत् जीवभावो अस्ति तावत् कामः अस्त्येव। अत एव कामः मनसः स्वभावः। अत एव क्वचित् कामभावः आयात्येव। अत एव कामभावः आयाति चेत् किञ्चिदपि फलमुत्पद्यते एव। अत एव नूतनं फलं नोत्पद्यते। काम्यकर्म इति पृथक् नास्ति। अत्र मीमांसकानां वेदान्तिनां भेदं पश्य। मीमांसकाः मन्यन्ते केवलं नित्यकर्माणि विहाय यानि वेदेषु उक्तानि तान्येव काम्यकर्माणि इति। केवलम् अग्निष्टोमयागः, एवं राजसूययागः इत्यादयः केचन यज्ञाः यागाः सन्ति, ते एव तान्येव काम्यकर्माणि इति। अत्र भाष्यकारैरुच्यते काम्यकर्माणि इति पृथक् न सन्ति, कामनया सहितं यत्किञ्चित् क्रियते तत् काम्यकर्म एव। नित्यकर्माणि अपि नित्यकर्म काम्यकर्मणोर्भेदो नास्ति। कामनारहिते नित्यकर्म भवति, कामनासहितं चेत् तदेव काम्यकर्म भवति। नित्यकर्माण्यपि अत्रोच्यते अस्मत्शास्त्रे, यो नित्यकर्माणि एव आचरति न तु काम्यकर्माणि नाचरति। वेदोक्तनित्यकर्माणि आचरति चेदपि तस्य फलं स्वर्गः एव, स्ववर्णाश्रमधर्मेण। सर्वेषां स्ववर्णस्य आचरणेन फलं स्वर्गमिति सर्वत्र अस्त्येव। काम्यकर्म नामकं कर्म पृथक् कर्म न करोति चेदपि यत्र कामः अस्ति चेत् नित्यकर्माण्येव काम्यकर्माणि भवन्ति, तस्य फलं भवत्येव। नित्यकर्मणां फलं न भवति इति कुत्रोक्तं? तत्रापि दोषो अस्ति। कदाचित् ब्रूते मीमांसकः नित्यकर्मणां फलं नास्ति इति ब्रूते। अत एव तत् काम्यकर्म न भवति। नित्यकर्मणाम् आचरणेन सन्यासवदेव भवति इति वदति। पुनरपि वदति नित्यकर्मणां पूर्वसञ्चितकर्म नश्यति इति। उपास्तदुरितक्षयो भवति इति। तत्र नित्यकर्मणाम् अनुष्ठानेन सर्वेषाम् उपात्तदुरितानां क्षयो न भवति। ममोपात्त समस्तदुरितक्षयाणां समस्तदुरितानां क्षयो न भवति नित्य। कुत इति चेत् क्वचित् महापापानि सन्ति। अल्पपापान्येव नित्यनैमित्तिककर्मभिः नश्यन्ति। महापापानि सन्ति चेत् तत्र प्रायश्चित्तकर्मभिरेव तत् नाशयितुं शक्यते। क्वचित् एवं भवति, प्रायश्चित् क्वचित्तु पापं तु महाघनिष्ठमस्ति। घनिष्ठपापम्, अत्यन्ततीव्रपापं यत्र अस्ति तत् प्रायश्चित्तकर्मणापि न नश्यति, केवलम् अनुभोक्तव्यमेव।
पापेषु पापकर्मसु अपि वैविध्यमस्ति। कानिचन अल्पपापानि चेत् नित्यनैमित्तिककर्मभिः इतोपि अल्पतमपापश्चेत् पश्चात्तापेनैव गच्छति। केवल पश्चात्तापेन भगवन्नामस्मरणेन गच्छति। अत्यन्त अल्पपापश्चेत्, इतोपि किञ्चित् पापश्चेत् किञ्चित् अधिकं चेत् नित्यकर्मणा नश्यति। इतोपि दृढतरः पापश्चेत् प्रायश्चित्तकर्मणा नश्यति। ततो अपि घनिष्ठं पापकर्म चेत् प्रायश्चित्तकर्मणापि न नश्यति। तत्फलम् अनुभोक्तव्यमेव। अत एव अयं मीमांसकपक्षः न युज्यते। केवलं कर्मभिरेव सर्वमपि सञ्चितकर्म नाशयामि इति मन्यते चेत् तन्न सिद्ध्यति। सर्वमपि सञ्चितं कर्म कथं नश्यति? अन्योपि विषयः, तत्र सञ्चितकर्मसु पुण्यकर्माणि सन्ति, पापकर्माणि सन्ति। पुण्यकर्माणि कथं नित्यकर्मणाम् अनुष्ठानेन पुण्यकर्माणि कथं नश्यन्ति? पुण्यकर्माणि भोगेनैव नश्यन्ति। पापकर्माणि किञ्चित् नित्यकर्मभिः अथवा प्रायश्चित्तकर्मभिः तत्रापि कानिचन एव नश्यन्ति, न तु सर्वाणि। अत एव अयं पक्षः कर्मभिरेव मोक्षः ज्ञानमनपेक्षितमेव इति ये आतिष्ठन्ते, ये मन्यन्ते, तेषां पक्षः दोषभूयिष्टः, शास्त्रविरुद्धः। शास्त्रे कर्मणैव मोक्षप्राप्तिः इति कुत्रचिदपि नास्ति। शास्त्रे उपनिषत्सु वा ब्राह्मणभागे वा कुत्रचित् कर्मणैव मोक्षः, आत्मस्वरूपप्राप्तिः इति साधनं कुत्रचिदपि नोक्तम्। युक्त्या च कर्मणां फलं तु किमपि परिच्छिन्नफलमेव भवति। कर्मणां फलं नित्यसिद्धं स्वतःसिद्धं कथं भवति? युक्त्या वक्तुं शक्यते कर्मणां फलं तु किमपि अपूर्वमेव भवति। अपूर्वमित्युक्ते अभिनवम्। अनुष्ठितस्य कर्मणस्य किमपि अभिनवं फलं जायते। नित्यसिद्धस्वरूपं कर्मभिः कथं प्राप्यते? नित्यसिद्धं तु सिद्धमेव अस्ति, केवलम् अज्ञानेन न ज्ञातम्, अप्राप्तमिव भाति। अज्ञानेन यद् अप्राप्तमिव भाति, कर्मणा तत् अज्ञानं कथं नश्यति? नित्यसिद्धं कर्मणा कथं प्राप्यते? अत एव एवं तादृशपक्षे बहवो दोषाः सन्ति। तथा अन्योपि विषयः, सर्वेपि मीमांसकाः कर्मणा मोक्षम् इति न अङ्गीकुर्वन्ति, कर्मणा स्वर्गमेव अङ्गीकुर्वन्ति प्राधान्येन। क्वचिदेव अनन्तरकालीन मीमांसकाः, तेषु अपि केचन एव एवं वदन्ति, बहु अल्पतरजनाः। अत एव सोऽपि पक्षः न युज्यते इति एतावत्पर्यन्तम् उक्तं मया। अधुना तं पक्षं परित्यज्य कुमारलभट्टेन उक्तस्तु प्रधानतया स्वर्गपक्ष एव। स्वर्गः एव पुरुषार्थः इति पक्षः। स्वर्गस्यैव परमपुरुषार्थत्वेन अङ्गीकुर्वन्ति। अत्र वैरुध्यं पश्य। बौद्धाः मोक्षमेव प्रधानं मन्यन्ते, मीमांसकाः स्वर्गमेव प्रधानं मन्यन्ते, परमपुरुषार्थं मन्यन्ते। एवं अत एव तयोः परस्परविरोधो अस्ति। ते व्यावहारिकप्रपञ्चस्य सत्यत्वमिच्छन्ति, व्यावहारिकप्रपञ्चः एव अपेक्षितः तेषां कृते। बौद्धाः व्यवहारप्रपञ्चोऽपि मिथ्या इति वदन्ति। बौद्धाः केवलं निर्वाणमेव प्राधान्येन अङ्गीकृत्य निर्वाणप्रधानाः बौद्धाः कर्मशास्त्रम् अवगणयन्ति। व्यवहारमेव अवगणयन्ति बौद्धाः, पारमार्थिकम् अवगणयन्ति मीमांसकाः। एवं परस्परविरुद्धाः एते एक्स्क्लूसिव् सन्ति। मीमांसकपक्षे अत एव मीमांसकानां दृष्ट्या बौद्धाः अत्यन्त अधमाः, अज्ञानिनः, मूर्खाः इव भान्ति। बौद्धानां पक्षे केवलकर्मवादिनः, कर्मफलवादिनः, ते अपि अविवेकिनः इव भान्ति। तेषां परस्परविरुद्धः। अत एव एतत् सम्यक् अभिज्ञाय अस्मदीयाः येषु दिनेषु बौद्धानां खण्डनं शङ्कराचार्येण कथं कृतम् इति
बौद्ध इत्युक्ते भाष्यकारैः सूत्रभाष्ये यत् बौद्धसिद्धान्तः निरस्तः तत्र तु केवलं पारमार्थिकसत्ताविषये एव निरासः कृतः। तेषां व्यावहारिकपक्षः न परिगणितः एव, न विचारितः एव। मीमांसकास्तु व्यावहारिकसत्तामेव अङ्गीकृत्य भाषन्ते, पारमार्थिकसत्ता तेषां पक्षे नास्त्येव। अत एव जगत् सत्यत्वमेव आतिष्ठन्ते, जगन्मिथ्या इति यत् शब्दं बौद्धानां शब्दं श्रुत्वा ते भृशं कुप्यन्ति, तेन अङ्गीकुर्वन्ति। एवं मीमांसकाः व्यावहारिकसत्ताम् एव प्राधान्येन गृह्णन्ति, प्राधान्येन न केवलं सदैव व्यावहारिकसत्तामेव अङ्गीकुर्वन्ति। कुतः? तेषां स्वर्ग एव परमपुरुषार्थः, कर्म अपेक्षितं। जीवस्य स्वभावस्तु कर्तृभोक्तृ एव, कर्तृभोक्तृ एव जीवस्वभावः। कर्तृभोक्तृतीतं जीवत्वं विहाय ब्रह्मलोकोऽपि नास्ति अथवा मोक्षोऽपि नास्ति, स्वर्ग एव पुरुषार्थः। अत एव तेषां मोक्षः अनित्यमोक्षः कञ्चित् कालं तिष्ठति, अनन्तरम् आयाति। आर्यसमाजिनः एतेषां मीमांसकानामेव पक्षम् अङ्गीकुर्वन्ति। यद्यपि मोक्षशब्देनैव व्यवहरन्ति, तेषां स्वर्गं मोक्षशब्देनैव व्यवहरन्ति, किन्तु मोक्षस्य कालपरिमाणं, कालव्यवधिं वदन्ति। कञ्चित् कालं मोक्षः तिष्ठति, अनन्तरं मोक्षं विहाय पुनरप्यायाति। मोक्षः अनित्यश्चेत् कथं मोक्षः इति आक्षेपे कृते सति, मोक्षस्य अनित्यत्वे सति कथं स मोक्षो भवति? मोक्षात् मोक्षं विहाय पुनरपि बन्धमाप्नोति? आं सत्यमिति वदन्ति, मोक्षं विहाय पुनरपि बन्धं प्राप्नोति तथा चेत् मोक्षः कथं भवति इत्युक्ते ते मन्यन्ते मोक्षः बहुदीर्घकालात् भवति, अत एव न दोषः इति। नित्यः इति वक्तुं शक्यते, नित्यः इति वक्तुं शक्यते। क्वचित् वेदवाक्यमप्येवम् अस्ति, अक्षय्यं वाव चातुर्मास्ययाजिनः, अक्षय्यं वाव चातुर्मास्ययाजिनः फलम् इति किञ्चित् वेदवाक्यमस्ति। चातुर्मास्ययाजिनः फलम् अक्षयं भवति इति वाक्यं तत्र। कथं कस्यचित् कर्मणः फलम् अक्षयं कथं भवति? तत्र मीमांसकाः तत् अक्षरशः गृहीत्वा वेदवाक्यमेव प्रमाणं तेषां। तत्र युक्तिविरुद्धं न पश्यन्ति, युक्तिविरुद्धमपि वचनबलात् अङ्गीकर्तुम् इच्छन्ति मीमांसकाः। यथा बैबल् कुरानादिषु उच्यते, युक्तिविरुद्धमपि वचनबलात् अङ्गीकर्तुम् इच्छन्ति। अत्र केवलं वचनबलात् नित्यं फलं कथं भवति, अक्षयफलं कथं भवति? बैबल् कुरानादि ग्रन्थेषु अपि केवलं तस्य मतस्य विश्वासेन अक्षयं फलं भवति, एकदा स्वर्गं गच्छति चेत् शाश्वतं तिष्ठति। कथं कर्मणः फलं कथम् अक्षयं तिष्ठति? न तिष्ठति। एते अपि युक्तिविरुद्धं वचनबलात् अङ्गीकर्तुम् इच्छन्ति। अत एव मीमांसकेषु अपि अयं दोषः अस्ति। अत एव भाष्यकारः आक्षिपति, अक्षय्यं अत्र अस्य वाक्यस्य अर्थम् एवं कुर्वन्ति, अक्षय्यं वाव चातुर्मास्य याजनः फलम् इत्युक्ते अक्षयम् इत्युक्ते दीर्घकालम् एव, चिरकाल अवस्थायी, चिरकालस्थायी इत्येव अर्थः, न तु वस्तुतः एव नित्यम् इति न अर्थः। अस्तु, अत्र वयं मीमांसकानां बौद्धानां पक्षयोर्मध्ये वैरुध्यम् अधिकृत्य विचारं कुर्मः। मीमांसकाः स्वर्गमेव मोक्षं मन्यन्ते, तदर्थं कर्म आचरितव्यं, नित्यनैमित्तिकं कर्म आचरितव्यं, तेन शरीरपतनात् परं स्वर्गं गच्छति इति। अत एव तेषां कृते व्यवहारप्रपञ्चः अपेक्षितः। व्यवहारप्रपञ्चः इत्युक्ते कः? व्यवहारप्रपञ्चः इत्युक्ते कर्मफलरूप कार्यकारणभावः।
कार्यकारणभावः एव खलु। अस्मिन् लोके कर्म आचरति, अनन्तरं कर्मण फलं स्वर्गे अनुभवति। स्वर्गं तु कार्यरूपं, मनुष्यलोकस्तु कारणरूपः। कारणं कार्यं, कर्म कर्मफलम्। अत एव प्रपञ्चः कार्यकारणभूतः प्रपञ्चः अपेक्षितः। तत्र किं कर्म आचरणीयं? कर्मबोधकस्तु श्रुतिप्रमाणम् अपेक्षितं। तत्र ईश्वरः किमर्थः? मीमांसका मन्यन्ते ईश्वरः किमर्थः? ईश्वरः अनपेक्षितः एव। वेदः उपदिशति, जगत् प्रतीयमानरूपेणैव सत्यं। जगत् येन रूपेण प्रतीयते तेन रूपेण तथैव सत्यम्। अत एव जगतः सृष्टिर्नास्ति। मीमांसकाः मन्यन्ते जगतः सृष्टिर्नास्ति, मनुष्यलोकस्य वा स्वर्गलोकस्य वा कस्यचन लोकस्य सृष्टिर्नास्ति, न कदाचित् अनीदृशं जगत् इति मन्यन्ते। न कदाचित् अनीदृशं जगत्। जगत् यथा दृश्यते तथैव सत्यमस्ति। तथैव सत्यभूतः जगदस्ति इति। तत्र अत एव ते नाङ्गीकुर्वन्ति, जगन्मिथ्या इति शब्दं श्रुत्वा ते कुप्यन्ति। अत एव मिथ्यात्वं तु बौद्धानामेव अस्ति इति मन्यन्ते। बौद्धानामेव मिथ्यात्वम्, अस्मत् सिद्धान्ते मिथ्यात्वं नास्त्येव इति। अत एव ते अत्यन्त किमुच्यते अभिनिविष्टमीमांसकाः। अभिनिविष्टमीमांसकाः वेदान्तविरोधिनः। शङ्कराचार्यं तु अवैदिकं मन्यन्ते। अस्मत् सम्प्रदाये अपि अभिनिविष्टमीमांसकाः शङ्कराचार्यम् अवैदिकं मन्यन्ते, यथा आर्यसमाजिनो मन्यन्ते। आर्यसमाजिनोपि वेदान्तं नाङ्गीकुर्वन्ति। आर्यसमाजिनोपि मीमांसकवदेव। ते व्यवहारपक्षवादिनः। परमार्थो नास्त्येव, तेषां व्यवहार एव परमार्थः। अत एव वेदान्ते तु व्यवहारदृष्टि पारमार्थिकदृष्टि इति दृष्टिद्वयमस्ति। व्यावहारिकसत्ता पारमार्थिकसत्ता इति सत्ताद्वैविध्यं, सत्तात्रैविध्यमपि अस्ति। अत्र तु सत्ताद्विविधसत्तापि अस्ति। अत एव कर्मकाण्डस्य आचरणं व्यावहारिकदृष्ट्या युज्यते। अत एव कर्मकाण्ड उपासनकाण्डमप्यस्ति, काण्डद्वयं। ज्ञानकाण्डं तु पारमार्थिकतत्त्वम् उपदिशति। एवं वेदान्ते उभयमपि अङ्गीकुर्मः। उभयस्यापि अङ्गीकारो अस्ति वेदान्ते। अत एव बौद्धाः एकदेशिनः, मीमांसकाः अपि एकदेशिन एव। सार्वदेशिकाः इत्युक्ते समग्रतया। सार्वदेशिक अत्र देशशब्दः विचित्रार्थे। देशः इत्युक्ते अंशः, सार्वदेशिकः इत्युक्ते समग्रः इत्यर्थः। देश इत्युक्ते विषयः, सार्वविषयः इत्युक्ते समग्रः पूर्णः इति, निखिलः इति। व्यवहारं परमार्थम् एतद्दृष्ट्या द्रष्टव्यं। नो चेत् यथा भाष्यकारैः यथा बौद्धानां खण्डनं कृतं, यथा मीमांसकानापि खण्डनं कृतं। भाष्यकारः यथा बौद्धानां खण्डनं कुर्वन्ति तथा मीमांसकानामपि कुर्वन्ति। अत एव मीमांसकानाम् एकदेशः, बौद्धाः अपि एकदेशः भवन्ति। अत एव समग्रार्थः, सम्पूर्णवेदस्य अर्थः भाष्यकारैरङ्गीक्रियते, अयं दोषः। अत एव पश्य, मीमांसकानां दोषः अस्त्येव। बौद्धानां कुत्र अस्ति दोषः, मीमांसकानां कुत्र? मीमांसकानां दोषः, ते उपनिषदपि कर्मकाण्डवत् उपनिषदामपि अर्थः कर्मकाण्डार्थं कुर्वन्ति। सृष्टिं नाङ्गीकुर्वन्ति। स्वर्गस्य स्वर्गादपि, स्वर्ग इत्युक्ते कार्यकारणभावमतीत्य स्वतःसिद्धब्रह्म नाङ्गीकुर्वन्ति।
कार्यकारणभावम् अतीत्य ते कार्यकारणभावमध्ये एव स्थातुमिच्छन्ति, कार्यकारणभावे एव स्थातुमिच्छन्ति। तत्तु व्यवहार एव, स तु व्यवहार एव। कार्यकारणभावे अवस्थानं तु व्यवहार एव, परमार्थस्तु कार्यकारणभावम् अतीत्य ब्रूते। अयं मीमांसकानां दोषः, महान् दोषः। अत एव ते जगत्सृष्टिं नाङ्गीकुर्वन्ति। कुतः? जगत्सृष्टि इत्युक्ते कार्यकारणभावस्यापि सृष्टिः। कार्यकारणभावस्यापि सृष्टिरस्ति चेत् सृष्टेः पूर्वं कार्यकारणभावो नासीत्। तेन किं भवति? निखिलस्यापि अखिलस्यापि कार्यकारणभावस्य मिथ्यात्वम् आपद्यते। अत एव ते नाङ्गीकुर्वन्ति जगत् सत्यमेव, जगतः सृष्टिर्नास्ति इति। अत्र विरोधः कुत्र इत्युक्ते श्रुतिविरोधो भवति। अत्र पश्य, सृष्टिः न केवलम् उपनिषत्सु प्रपञ्चसृष्टिः प्रतिपादिता अस्ति, ब्राह्मणभागे आरण्यकभागे कर्मकाण्डेपि जगत्सृष्टिर्वर्णिता अस्ति। अत्र मीमांसकानां पश्यः वेदविरुद्धः। यद्यपि मीमांसकाः वयं वेदानुयायिनः वेदस्य रक्षकाः इति मन्यन्ते, किन्तु अर्थविषये विचारिते सति ते अपि पूर्णतया वेदं नाङ्गीकुर्वन्ति। उपनिषदं तु कर्मकाण्डानुगुण्येन अर्थं कुर्वन्ति। उपनिषदां कार्यकारणभावमेव अङ्गीकुर्वन्ति, तत्रापि वेदोक्तसृष्टिं नाङ्गीकुर्वन्ति। पश्य, तत्रापि वेदैकदेशिनः इति वक्तव्यं भवति। यद्यपि ग्रन्थतः उपनिषदः ग्रन्थतः अङ्गीकुर्वन्ति। उपनिषदः इत्युक्ते द्वितीया बहुवचनम्। उपनिषदः इति द्वितीया बहुवचनम्। उपनिषत्तुಗಳನ್ನು इति। उपनिषदः ग्रन्थतः अङ्गीकुर्वन्ति, अर्थतस्तु कर्मकाण्डार्थमेव तत्र गृह्णन्ति मीमांसकाः। आर्यसमाजिनः उपनिषदमेव नाङ्गीकुर्वन्ति, केवल संहिता एव वेदः, अन्यस्तु केवलं लौकिकग्रन्थः। ब्राह्मणभागः, आरण्यकभागः, उपनिषच्च एतत् सर्वं ऋषिभिर्लिखितलौकिकग्रन्थः, न तु अपौरुषेयप्रमाणं स्मृतिवत् पुराणवत् लौकिकग्रन्थः इति मन्यन्ते। अत एव ग्रन्थेषु एव यत् कर्मकाण्ड अनुगुणवाक्यानि सन्ति तान्येव गृहीत्वा अवशिष्टवाक्यानि अप्रामाणिकानि अविवेकि अज्ञानिभिः लिखितानि इति ते निराकुर्वन्ति। ग्रन्थमेव अप्रामाणिकं वदन्ति आर्यसमाजिनः। मीमांसकाः यद्यपि ब्राह्मणम् आरण्यकम् उपनिषदश्च ग्रन्थतः अङ्गीकुर्वन्ति, किन्तु तस्य अर्थं तु कर्मकाण्डानुगुण्येन कुर्वन्ति। अयं भेदः प्राचीनमीमांसकाः, प्राचीन इत्युक्ते अस्मत् साम्प्रदायिकमीमांसकाः, अति आर्यसमाजिनोर्मध्ये अयं भेदः। ಈಗ ಬೌದ್ಧಾस्तु वेदमेव नाङ्गीकुर्वन्ति। नाङ्गीकुर्वन्ति इत्युक्ते तत् वेदस्य तत्र अत्र पश्य, तत्रापि भेदो अस्ति। बुद्धवचनेषु, साक्षात् बुद्धवचनेषु त्रिपिटिकेषु वेदस्य निराकरणं नास्ति, किन्तु वेदोक्तकर्मणाम् अनित्यत्वात् लौकिकफलमेव जायते, अत एव निर्वाणं न ददाति इति वेदनिन्दां करोति। निर्वाणाय अनुपयोगी इति सर्वं निन्दां करोति, किन्तु वेदस्य प्रामाण्यं न निराकरोति। वेदस्य तु फलं स्वर्गफलम् अस्ति, तत्रापि क्वचित् अङ्गीकरोति, क्वचित् तत्र किमुच्यते केषुचन कांश्चन यज्ञान् अङ्गीकरोति, कांश्चन निराकरोति। यत्र पशुहिंसारहित पश्वालम्बनरहितयज्ञान् अङ्गीकरोति, पश्वालम्बनं न अङ्गीकरोति। तत्रापि किन्तु मांसभक्षणं तु अङ्गीकरोति। तत्र पश्य, मांसभक्षणम् अङ्गीकरोति। एतत्तु विस्तरेण विचारितं पूर्वमेव। अयं तु विस्तरेण विचारितः, पुनः पिष्टपेषणं भवति इति पुनः न वदामि, संक्षेपेण परामृश्य संक्षेपेण अनूद्य अग्रे गच्छामि। अत एव कर्मकाण्डं वेदस्य कर्मकाण्डे कर्मणि
कर्मसु आचरितेषु फलं भवति, किन्तु अनित्यफलमिति तदुपेक्ष्य केवलं निर्वाणम् उपदिशति। अत एव वेदस्य अप्रामाणिकता इति नोक्ता बुद्धेन यद्यपि साक्षात्, किन्तु अनन्तरकाले तस्य अनुयायिनस्तु वेदविरोधिनो जाताः। वेदम् अप्रामाणिकमेव, वेदं तु प्रमाणं नाङ्गीकुर्मः, बुद्धवचनमेव प्रमाणमिति बुद्धवचनं वेदस्थाने निधाय बुद्धवचनानां वेदसाम्यं मन्यन्ते। बुद्धवचनान्येव वेद यदि कस्यचिदपि न कश्चन ग्रन्थः प्रमाणं चेत् तर्हि बुद्धवचनमपि ग्रन्थ एव, तस्यापि अप्रामाण्यम् अङ्गीकर्तव्यम्। तस्यापि अप्रामाण्यं, यदि ग्रन्थः एव अप्रमाणं चेत्, यदि ग्रन्थः अप्रमाणं न भवति ग्रन्थमात्रेण, तर्हि मीमांसकवत् ग्रन्थम् अङ्गीकृत्य वेदान्तिवत् कर्मफलस्य अनित्यत्वात् वयं नित्यं मोक्षम् अङ्गीकुर्मः इति एवं वदेयुः। किन्तु ते व्यावहारिकसत्ताम् उपेक्षन्ते अनुयायिनः, ते बुद्धस्य अनुयायिनः। समयो जातः, स्वल्प इदे। सो बुद्धस्य अनुयायिनः व्यावहारिकसत्तामेव नाङ्गीकुर्वन्ति, वेदमपि नाङ्गीकुर्वन्ति। एवम् अतिवादिनो जाताः बुद्धस्य अनुयायिनः। तत्र पश्य, बौद्धं त्रिविधमस्ति। बौद्धं त्रिविधम् अथवा चतुर्विधमस्ति। चतुर्विधमिति वक्तुं न शक्यते, त्रिविधमेव। एकस्तु साक्षात् बुद्धवचनानि, तत्र तु वेदप्रमाणं न निराकृतं, कर्मफलं सर्गादयो न निराकृताः, तथापि निर्वाणस्य प्राधान्यम् उच्यते। सर्वकर्मणां त्यागः, सन्यासः, केवल अष्टाङ्गिकमार्गस्य ध्यानयोगस्य विपश्यनाध्यानस्य अनुष्ठानं केवलं निर्वाणप्राप्तिः इति प्राधान्येन उच्यते। यद्यपि कर्म न निराकृतं, वेदप्रमाणं न निराकृतं, किन्तु बुद्धस्य अनुयायिभिः वेदप्रामाण्यं निराकृतम् अनन्तरकाले। एतत् द्वितीयपक्षः, द्वितीयं बौद्धं। तृतीयबौद्धं पुनः यदा तन्त्रशास्त्रम् आगतं, तत्रापि बहूनि कर्माणि आगतानि। हिन्दूधर्मवदेव वैदिकधर्मवदेव कर्मफलम् उपासनानि बहूनि सन्ति। कर्माणि, उपासनानि, देवतानाम् अर्चनं, यहलोकं परलोकं सर्वमपि अङ्गीकुर्वन्ति। सर्वं तदा तृतीयस्तु अस्मत् पुराणवदेव भवति, पूर्णतया हिन्दूमतवदेव भवति। हिन्दूधर्मे पुनरपि सम्प्रवेशितम् इति भाति। पुनरपि हिन्दूधर्मादेव जातं बौद्धं पुनरपि वैदिकधर्मे एव प्रवेशितम्। यद्यपि वेदनाम्ना नोच्यते, किन्तु तन्त्रशास्त्रनाम्ना तेषाम् अधुनातन बौद्धस्य सिद्धान्ते दृष्टे सति हिन्दू बौद्धयोः भेदः नास्त्येव। कर्म उपासना ज्ञानम् त्रिविध साधनानि सन्ति। यथा अस्मासु सन्ति, तेषु अपि त्रिविधमस्ति। एवं दृष्टे सति भेदः एव नास्ति। अस्तु, अत एवं त्रैविध्यं बौद्धमस्ति। समयो जातः, किञ्चित् उक्त्वा द्वित्रिवाक्यानि उक्त्वा समापयामि। चतुर्थं बौद्धं तु केवलं राजकीयं राक्षसबौद्धं। कम्युनिस्ट् जनैः बौद्धं गृहीत्वा बौद्धं हिन्दूधर्मस्य विरोधित्वेन कम्युनिस्ट् सिद्धान्तस्य अनुकूलत्वेन व्याख्यातं। कम्युनिस्ट् जनैः कोशाम्बी, टी.डी. कोशाम्बी, राहुल संकृत्यायनादिभिः बौद्धं गृहीत्वा कम्युनिस्ट् सिद्धान्तस्य अनुकूलवत्, हिन्दूधर्मस्य विरोधवत् ते नास्तिकत्वमेव बौद्धम् इति तथा व्याख्यातं तैः। अनन्तरम् अम्बेड्कर् जनैः तस्यापि किमपि राजकीयमेव सिद्धान्तः कृतः। एतत्तु केवलम् अशिष्टाः इति उभौ कम्युनिस्ट् जनश्च अम्बेड्कर् अनुयायिनश्च उभावपि अशिष्टजनाः इति तेषां बुद्धस्य नाम प्रयुज्य तत् केवलं राजकीयार्थं वा द्वेषार्थमेव उपयुज्यते। तत्र साधनं नास्ति, सिद्धान्तो नास्ति, प्रयोजनमपि किमपि शिष्टसम्मतः उत्तमं प्रयोजनं नास्ति। किमपि शिष्टसम्मतं स्वर्गं वा मोक्षं वा किमपि उत्तम आध्यात्मिकसाधनमेव नास्ति, केवलं राजकीयम्। अत एव तत् बौद्धं न शक्यते, तस्य दुरुपयोगः एव। अस्तु नाम।
ಓಕೆ, एतावत्पर्यन्तम् उक्तम्। अधुना उपनिषदं पठिष्यावः आगामि पाठे। तत्र लोकसृष्टिः उच्यते अस्माकं। व्यवहारसिद्ध्यर्थं लोकसृष्टिः, परमार्थसिद्ध्यर्थं निखिलजगतः सृष्टिः। एवं सृष्टेः दैविध्यम् अस्ति। निखिलजगतः सृष्टिः, जगदन्तर्गतलोकानां सृष्टिः, व्यावहारिकदृष्ट्या पारमार्थिकदृष्ट्या एवं उभयविधसृष्टिरपि अत्र ऐतरेय उपनिषदे अस्ति। किञ्चित् वैशेषिकानामपि पक्षः वक्तव्यः, तदपि श्वो वक्ष्यामि। अस्तु नाम। ओम शान्ति शान्ति शान्ति। ओ अद्य भानुवासरो वा? ओ अस्तु अस्तु, हागाದರೆ ಅದನ್ನು ಸಾಕು ಮಾಡು. ಇವತ್ತು ಭಾನುವಾಸರವಾ? ಅಲ್ಲಪ್ಪ, ಭಾನುವಾಸರ ಆದರೆ ಆಯಿತು, ಮುಗಿಸೋಣ, ಪರವಾಗಿಲ್ಲ. ನಾಳೆ ಸ್ವಲ್ಪ ಒಂದು ಹೇಳುವುದು, ಮತ್ತು ನಾನು ಕೆಲವು ದಿವಸ 3-4 ದಿವಸ ಆಗುತ್ತದೆ. ನಾನು ಅದೇನು ಅದೇ ಕೂಡ್ಲಿಕ್ಕೆ ಬಂದ ನಂತರ ಯಾವಾಗ ಸೆಟ್ಲ್ ಆಗ್ತದೋ 2-3 ದಿವಸ ಆಗಬಹುದು. 2-3 ದಿವಸ ತೊಗೊಂಡು ನಂತರ ಹೇಳ್ತೀನಿ. ನಾನು ಮೆಸೇಜ್ ಆದರೂ ಮಾಡ್ತೀನಿ ಅಥವಾ ಫೋನ್ ಆದರೂ ಮಾಡ್ತೀನಿ. ತಾವತ್ ಪರ್ಯಂತ ಅಸ್ತು. ಓ